श्रीमात्रे नमः श्रीकामाख्यास्तोत्रं जय कामेशि चामुण्डे जय भूतापहारिणि जय सर्वगते देवी कामेश्वरि नमोऽस्तु ते विश्वमूर्ते शुभे शुद्धे विरूपाक्षित्रिलोचने भीमरूपे शिवे विद्ये कामेश्वरि नमोऽस्तु माला जये जये जम्भे भूताक्षिक्षुपिते क्षये महामाये महेशानी कामेश्वरि नमोस्तु ते देवी सर्वभूतक्षयङ्करी काली च विकराली च कामेश्वरि नमोऽस्तु ते काली कराल विक्रान्ते करालविक्रान्ते हरप्रिये सर्वशास्त्रसारभूते कामेश्वरि नमोऽस्तु ते कामरूपप्रदीपे च नीलकूटनिवासिनि निशुम्भशुम्भमथनि कामेश्वरि नमोस्तु ते कामाख्ये कामरूपस्थे कामेश्वरि हरिप्रिये कामनां देहि मे नित्यं कामेश्वरि नमोस्तु ते वपान्यम तथा ठिभुवनेश्वरी महिषासुर वधेदेवी कामेशरी नमोस्तु ते झागत महाभीमें कामख्येसुविं जयकामे कामेश्वरी नमोस्तु भ्रष्टराव्यो यदा राजा नवम्यां नियतः शुचिः अष्टम्यां च चतुर्दश्यामुपवासी नरोत्तमः संवत्सरेण लभते राज्यं निष्कण्टकं पुनः य इदं शृणुयाद्भक्त्या तव देवि समुद्भवं सर्वपापविनुर्मुक्तः परं निर्वाणमृच्छति श्रीकामरूपेश्वरिभास्करप्रभे प्रकाशितां भोजनिभायतानने सुरारिरक्षस्तुतिपातनोत्सुके त्रयीमये देवनुते नमामि सितासिते रक्तपिशङ्कविग्रहे रूपाणि यश्चाः प्रभ प्रतिभान्तितानि विकाररूपा च विकल्पितानि शुभाशुभानामपि तां नमामि कामरूपसमुद्भूते काम सके विश्वाधारे महामाये कामेश्वरि नमोऽस्तु ते अव्यक्तविग्रहे शान्ते सन्तते कामरूपिणि कालगम्ये परे शान्ते कामेश्वरि नमोस्तु ते या शुषुम्नां तरालस्था चिन्त्यते ज्योतिरूपिणी प्रणतोऽस्मि परां वीरां कामेश्वरि नमोऽस्तु ते दंष्ट्राकरालवदने मुण्डमालोपशोभिते सर्वतः सर्वगे देवी कामेश्वरि नमोऽस्तु ते चामुण्डे च महाकालिकालिकपालहारिणि పాశహస్తే దండహస్తే కారి నమోస్తుతే చాముండే కులమాస్యే తీక్ష్ణదంష్ట్రే మహాబలే శవయానస్థితే శ్రీ కామాఖ్యా స్తోత్రం నా ఈ ప్రయత్నం మీకు నచ్చినట్లయితే భక్తి అన్లిమిటెడ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకుని మీ అభిప్రాయాలను కామెంట్స్ రూపంలో తెలియజేయండి